सप्त समितकृताः यज्ञं धन्वानाः अभग्नं वरुणं वसुं तयज्ञं भर्गिणि प्रोक्षल्न वरुणं जातभक्रतः तेन देवा अगजन्दा लाब्जारिणगच्छगे तस्माद्यज्ञाः सर्वकुतः संवृतं मृडदाज्यं वदो गच्छागच्छक्रे वायं व्याने आरम्या ग्राम्याचगे तस्माद्यज्ञाः सर्वकुतः ऋजः सामानि जज्ञिरे छन्दागं सुजज्ञिरे तस्माद् अजुस्तस्मादजागता तस्मादस्मा अजागन्दा एके चोभयाततः गावो गजज्ञिरे तस्माद् आजाता अजाभयः यत्पुरुषं व्यददुः कथितां व्यकल्पगल् मुखं गमत्यगौ बाहो पूर्वपाता मुच्यते ब्राह्मण आत्यपकमादेत् बाघोराजन्यकृतः ओरो तदत्यगद्वैः सह बभ्यागुं सोत्रो अजागता चन्द्रमा मनसो जातः चट्टो सूर्यो अजागता मुखागिन्द्रश्चाग्निश्च प्राणाद्वायुरजागता नाभ्या आसीदन्तरिक्षं श्रेष्ठोऽद्यौ समवर्तता बभ्याम्बो भेत्ति सत्सोत्रात् तथा लोकागुम्बकल्पगल् वेदागभेदं वरुणं महान्तम् आदित्यवर्णं तपदस्तु पारे सर्वाणि रूपाणि विजत्यतीरः नामानि कृत्वा विभत निगदास्ते ॐ शान्तिः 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 गोविन्द